नमो अस्तु सर्पेभ्यो एके च पृथिवीमना ये अंतरिक्षे ये दिव्येभ्यः सर्पेभ्यो नमः ये धोरोचने दिवो ये वा सूर्यश्च रश्मिषा ये श्यामस्य सदकृतं देभ्यः सर्पेभ्यो नमः या च भूयात् दानानां ये वा वनस्पतिकं वृणो ये वा वटेश शतदेवेभ्यः सर्पेभ्यो नमः इदगं सर्पेभ्यः गिरश्चतुष्टम् आश्लेषा एषामनयति चेतः ये अंतरिक्षं पृथिवीक्षयन्ते तेन सर्पा सौमागमिष्टाः ये रोचने सूर्यस्यापि सर्पाः ते दिवं देवीवन सञ्चरन्ते ते श्यामाश्लेषमनियन्तिकाम् तेभ्यः सर्पेभ्यो मध्यमज्जहामे युगस्वैरसमायुतैः काले हरित्वमापन्नैः इन्द्रायायै सहस्रैक अग्निर्वारशिवसनः वायुस्तेना सुगत्रुकः संवत्सरो सुवर्णैः नित्यास्थेन चरास्तवान्